आम ये के भी प्रार्थनां कृत्वा प्रार्थनां कुर्वन्तु अहं कर्तुं शक्नोमि वा प्रार्थना? एवम् एवम् कुर्वन्तु। अस्तु येनाक्षर समाम्नायम अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरह पुंसां विमलैः सप्तवारिभिः तमश्चाव्याज्ञानजं विन्यं तस्मै पाणिनये नमः। पक्ककारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतस्मि मुनित्रयम्। एवम् इदानीं पारायणं कुर्मः। दश दश श्लोकाः पठनीयाः इति ह्यः अस्माभिः चिन्तितम्। अतः दश दश श्लोकानाम् अनन्तरं नूतनः पारायणं करोति चेत् सम्यक् भवति। आरम्भं केपि कुर्वन्तु। अत्र अहं करोमि। आम् एवम् एवं कुर्वन्तु। अत्र कृपया भवन्तः हैंड रेस मा कुर्वन्ति। अतः हैंड रेस कारणेन भवन्तः किं वक्तुम् इच्छन्ति इति अहं न अवगच्छामि। अतः चाट द्वारा सूचयन्तु अथवा वदन्तु, चिन्ता नास्ति। महोदय श्लोकानां अर्थान् अर्थानपि वदतु अस्तु। पुनरेकवारं अहं सर्वेषां वा in briefly संक्षिप्तेन अस्तु अवगतम्। अहं प्रथम दश श्लोकान् पारायणं करोमि। एवम् एवम्। अतः शिक्षां प्रवक्ष्यामि पाणिनीयं मतं यथा शास्त्रानुपूर्वं तद्विद्यात् यदोक्तं लोकवेदयोः प्रसिद्धमपि शब्दार्थम् अविज्ञातम् अबुद्धिभिः पुनर्व्यक्तीकरिष्यामि वाच उच्चारणे विदम्। त्रिषष्टिर्चतुर्षष्टिर्वा वर्णा शम्भुमते मताः प्राकृते संस्कृते चापि स्वयं प्रोक्ता स्वयंभुवा स्वरा विंशतिरेकश्च स्पर्शानां पञ्चविंशतिः यादयश्च स्मृता ह्यष्टौ चत्वारश्च यमा स्मृताः अनुस्वारो विसर्गश्च अह् कौ पौचापि पराश्रितौ दुस्पृष्टश्चेति विज्ञेयो लुकारप्लुत एव च आत्मा बुद्ध्या समेत्यार्थान् मनो युङ्क्ते विवक्षया मनः कायाग्निमाहन्ति स प्रेरयति मारुतम्। मारुतस्तूरसि चरन् मन्द्रं जनयति स्वरं प्रातः सवनयोगन्तं छन्दो गायत्रमाश्रितम् कण्ठे माध्यन्दिनयुगं मध्यमं त्रैष्टुभानुगं तारं तार्तीयसवनं शीर्षण्यं जागतानुगम्। सोदीर्णो मूर्ध्न्यभिहतो वक्त्रमापद्य मारुतः वर्णाञ्जनयते तेषां विभागः पञ्चदा स्मृतः स्वरतः कालतः स्थानात् प्रयत्नानुप्रदानतः इति वर्णविदः प्राहुर्निपुनन्तन्निबोधत। धन्यवादः। इदानीम् एतेषां दशानां श्लोकानाम् अर्थः भवद्भिः ज्ञायते वा अथवा कस्यापि श्लोकस्य अर्थः वक्तव्यः अथवा नाम प्रथमादपि किञ्चित् वदामि। अत्र अथ इतः परं शिक्षां प्रवक्ष्यामि पाणिनीयमतानुसारेण इति अत्र प्रतिज्ञा क्रियते। लोके वेदे च यत् नाम भाषणं वर्तते तद्भाषणमाश्रित्य शास्त्र नाम विविधप्रातिसाक्ष्येषु इतरासु शिक्षाश्च यद्यद् उक्तं तत्सर्वम् अनुसृत्य इदानीम् अहम् इतः परं शिक्षां कथयिष्यामि इति अत्र प्रतिज्ञा क्रियते। शास्त्रानुपूर्वं नाम प्रातिशाख्यादिषु सर्वत्रापि यदुक्तं तदनुसरणपूर्वकं लोकवेदयोः उच्चारणज्ञानं यद्वर्तते तद्वक्तुं पाणिनीयमतानुसारेण इतः परम् अहं प्रयतिष्ये इति अत्र उच्यते। इदानीं लोके शब्दाः सर्वैः
अनायासेन उच्यन्ते लघुना प्रयासेन ज्ञात्वा एव उच्यन्ते पुनः अतः ते सर्वे कथं ते वदन्ति इति स्वयमेव जानन्ति खलु अथवा इतरेभ्यः प्राचाख्येभ्यः वा अन्येभ्यः ग्रन्थेभ्यः वा जानन्ति एव खलु अतः अत्र पुनः कथनस्य अपेक्षा का इत्युक्ते लोके जनाः स्वयं वदन्ति इति कृत्वा ते अवगच्छन्ति ते जानन्ति ते के इत्युक्ते उत्तमाः जानन्ति नाम ये बुद्धिमन्तः सन्ति ते जानन्ति ये मन्दबुद्धयः भवन्ति ते न जानन्ति इति कृत्वा तेषामपि उच्चारणज्ञानम् अनायासेन भवतु इति अहम् इतः परं वर्णोच्चारणविधिं पुनः स्पष्टीकरिष्यामि इति अत्र उच्यते लोकवेदयोः वर्णज्ञानं यद्वर्तते तत् प्रसिद्धं चेदपि अबुद्धिभिः अविज्ञातम् इति कृत्वा पुनः वर्णोच्चारणविधिं व्यक्तीकरिष्यामि स्पष्टीकरिष्यामि इति किमर्थम् अस्य आरम्भः क्रियते इति प्रयोजनम् अत्र दर्श्यते अनन्तरं तत्र मन्दबुद्धिभिः इति पदं कान् सूचयति मन्द इत्युक्ते मन्द वर्णोच्चारणकाले किं वयं कुर्मः इति ते स्वयं ये स्वयं ज्ञातुं न शक्नुवन्ति ते अथवा प्रातिशाख्यादिषु विषयगाम्भीर्यं वर्तते इति कृत्वा तत्र ये परिश्रमं कर्तुं न शक्नुवन्ति ते इति यदि स्वयं ये प्रतिभावन्तः भवन्ति ते वर्णोच्चारणकाले किं कुर्वन्ति इति ते जानन्ति अथवा योगशास्त्रानुसारेण योगमार्गेण अन्तः किं क्रियते चेत् वर्णाः बहिः निस्सरन्ति इति ज्ञायते परन्तु ये योगिनः न सन्ति ये प्रतिभावन्तः न सन्ति ते अन्ययापि प्रकारेण अन्ययापि रीत्या ज्ञातुं शक्नुवन्ति कथम् इत्युक्ते प्रातिशाख्यादीन् पठित्वा परन्तु प्रातिशाख्यानि बृहत्तमानि भवन्ति तदध्ययनं कष्टकरं भवति सामान्यानि अतः तादृशानां कृते उच्यते इत्युच्यते मन्दबुद्धयः इत्युक्ते ते ये ये प्रातिशाख्यानि न पठितानि ते मन्दबुद्धिभिः ये ये यैः एवं यैः प्रातिशाख्यादिकं न पठितम् अथवा यैः स्वतः ज्ञातुं न शक्यते प्रातिशाख्यान्यपि नाम शिक्षो वर्णोच्चारणरीतिमेव प्रकटयन्ति परन्तु ये स्वतः ज्ञातुं शक्नुवन्ति तेषां तदपि नापेक्षितम् प्रातिशाख्यम् इत्युक्ते वेदस्य पदानां वर्णानाम् उच्चारणरीतिः कथं भवति इति प्रतिवेदं प्रतिशाखं उच्चारणरीति प्रतिपादयितुं केचन ग्रन्थाः भवन्ति ते ग्रन्थाः प्रातिशाख्यग्रन्थाः इत्युच्यन्ते नाम वेदमन्त्रेषु पदोच्चारणं कथं कर्तव्यं तत्र वेदमन्त्रेषु पदविभागः कथं कर्तव्यः तत्र उदात्तादिस्वरविवरणं कथं कर्तव्यम् इत्यादिकं तत्र निर्णीयते वस्तुतः तत्र अर्थदृष्ट्या विवरणं न भवति शब्ददृष्ट्या एव विवरणं भवति कुत्र कः स्वरः कर्तव्यः अथवा कथं उच्चारणं कर्तव्यम् इत्यादिकं प्रातिशाख्ये उच्यते वर्ण तदन्तर्भागत्वेन वर्णाः कति सन्ति अक्षरनाम किम् इत्यादिकं वर्णसम्बन्धिज्ञानमपि प्रातिशाख्येषु विचारितं भवति महोदय मम एकैकः मम एकः प्रश्नः व्यक्तीकरिष्यामि अत्र कः कः वदति कर्ता पाणिनीयशिक्षाकर्ता पाणिनीयशिक्षाकर्ता कः इति प्रायः वयं न जानीमः पाणिनिः नास्ति इति जानीमः यतः अन्ते पाणिनेः नामसङ्कीर्तनम् अस्ति इति कृत्वा पाणिनिः नास्ति चेदपि पाणिनिशिष्यः कश्चित् इति मन्तव्यं पाणिनिशिष्यः वा पाणिनीयव्याकरणानुसारि पाणिनि साक्षात् पाणिनिशिष्यः भवितुम् अर्हति नार्हति वयं तत्र किमपि वक्तुं न शक्यते आचार्य प्रातिशाख्यग्रन्थाः इदानीमपि लभ्यन्ते वा आम् बहूनि नाम प्रायः चत्वारि लभ्यन्ते भवन्तः इण्टर्नेट् मध्येपि दृष्ट्वा पठितुं शक्नुवन्ति सर्वे लभ्यन्ते अस्तु इदानीं त्रिषष्टिः चतुष्षष्टिर्वा वर्णाः
वर्तन्ते शम्भुमते नाम माहेश्वर सूत्राणि आश्रित्य इमे वर्णाः वर्तन्ते इत्युक्तं हा प्राकृते संस्कृते चापि स्वयं प्रोक्ता स्वयं भुवा नाम प्राकृत भाषायां एवं संस्कृत भाषायां च ब्रह्मणा इमे स्वयं प्रोक्ताः इत्यर्थः अत्र पुनः नाम सांप्रदाय भेदः वर्तते अत्र इयं शिक्षा सा कथं सांप्रदाय भेदः इत्युक्ते शिक्षायां एवं शिक्षायाः व्याकरणस्य अपि शिवपरम्परा ब्रह्मपरम्परा इति परम्पराद्वयं वर्तते इत्युच्यते शिवपरम्परायाम् अत्र पाणिनीयव्याकरणम् ऐन्द्रव्या नाम एतत् सर्वं भवति शिवपरम्परायाम् इदं पाणिनीयव्याकरणं भवति ब्रह्मपरम्परायां विभिन्नानि व्याकरणानि सन्ति एवमेव शिक्षायाः अपि शिवपरम्परा शिक्षा ब्रह्मपरम्पराशिक्षाः अपि सन्ति अत्र पाणिनीयशिक्षायाम् अत्र उभयोः सम्मेलनम् अस्ति इति वक्तुम् अत्र स्वयंभुवा प्रोक्ताः शम्भुमते मताः इति उभयोः नाम गृहीतमिति कस्मिंश्चित् व्याख्याने उक्तम् अस्तु अयविषः विषयः इदानीं साक्षात् अस्माकं सम्बद्धः नास्ति परन्तु भवती ज्ञातव्यं प्राकृतभाषा इति वदामः किं संस्कृतभाषातः सर्वप्रथमम् आगता भाषा प्रकृतेः आगता भाषा प्राकृतभाषा प्रकृतिः संस्कृतं प्रकृतेः आगता प्राकृतं सर्वप्रथमम् आगता तदनन्तरं तस्याः तस्याः प्राकृतभाषायाः एव इदं वयं दृश्यमान याः भाषाः पश्यामः ताः सर्वापि भाषाः आगताः इति उच्यन्ते परम्परया प्रथमं तावत् संस्कृतादागतं प्राकृतं प्रकृतिः संस्कृतं प्रकृतादागतं प्राकृतम् इदानीमपि प्रचलति वा प्राकृतभाषा इदानीम् इत्युक्ते प्राकृतभाषा व्याकरणानि उपलभ्यन्ते परन्तु साक्षात् प्राकृतभाषा इदानीं नास्ति इदानीं कुत्रापि प्राकृतभाषा श्रूयन्ते इदानीं हिन्दी वा अथवा अस्माकं प्रान्तीयभाषा सर्वापि प्राकृतभाषा एव कदाचित् प्राकृतभवाः भवन्ति इदानीं प्राकृतभाषा तु इदानीं नास्ति परन्तु प्राकृतभाषा व्याकरणं तु लभ्यते प्राकृतव्याकरणमिति अत्यन्तं प्रसिद्धं व्याकरणमस्ति भवन्तः इदानीमपि द्रष्टुं ज्ञातुं शक्नुवन्ति संस्कृतभाषा व्याकरणमस्ति इदानीन्तनकाले संस्कृतं विहाय पालिव्याकरणमप्यस्ति पृथक् प्राकृतसर्वस्वम् इत्यपि अस्ति तदेव प्राकृतव्याकरणम् इति पदेन कथ्यते हेमचन्द्रव्याकरणम् इत्युच्यते यदहं दोषम् अवदामि इत्येवं चिन्तयामि अहम् अनन्तरं पुनः तद्विषये स्थिरीकरिष्यामि हेमचन्द्रव्याकरणम् इत्युच्यते नाम प्राकृतव्याकरणम् महोदय अत्र त्रिषष्टि च चतुष्षष्टि अर्थः वदतु त्रिषष्टिः इत्युक्ते इदानीं लकारः एकः अस्ति नास्ति इति द्विधा विप्रतिपत्तिः अस्ति लकारः अस्ति इति गण्यते तर्हि त्रिषष्टिः भवति न चतुष्षष्टिः भवन्ति नास्ति इति गण्यते तर्हि त्रिषष्टिः भवन्ति एवमेव अत्र महान् विचारः अस्ति इतः पूर्वमपि ह्यस्तनकक्षायां मया उक्तं नाम रङ्गस्यापि पृथक् वर्णत्वं केचित् इच्छन्ति तेषां मते लकारः वर्णः नास्ति लकारस्य स्थाने रङ्गस्य ग्रहणं भवति रङ्गं गणयित्वा तदा चतुष्षष्टिः भवन्ति इति नाम इतरस्मिन् व्याख्याने अस्ति रङ्गम् इत्युक्ते रङ्गः इत्युक्ते अस्माकम् उक्तं खलु नाम अनुनासिकवर्णः यदा पर्व भवति तम् अनुनासिकवर्णम् आधारीकृत्य पूर्वत्र अनुनासिकत्वं भवति तर्हि तस्य रङ्गवर्णः इत्युच्यते वस्तुतः एतद् वेदे एव भवति लोके एते रङ्गवर्णाः न भवन्ति अग्रे वयं पश्यामः इतः पूर्वमपि दृष्टम् अग्रेपि वयं पारायणसमये द्रष्टुं शक्नुमः अस्तु इदानीं प्राकृतभाषा नास्ति इति प्रयोगे नास्ति इति मत्वा संस्कृतं विहाय
वा भाषाः प्राकृताः इति वक्तुं इति वयं मन्तुं शक्नुमः वा? अवश्यं, प्रकृतेः आगतं प्राकृतं, प्रकृतिः संस्कृतं, तस्मादागतं सर्वमपि प्राकृतम् इति स्वीकारे किमपि कष्टं नास्ति. वस्तुतः अस्माकं सिद्धान्तः स एव, संस्कृतादेव सर्वासां भाषाणाम् उत्पत्तिः जाता इत्येव. अस्माकं शब्दब्रह्मसिद्धान्तः कश्चन वर्तते. शब्दब्रह्मसिद्धान्तः इत्युक्ते संस्कृत वाचामेव शब्दब्रह्मसिद्धान्तः इति नास्ति, सर्वेषां वचसां शब्दब्रह्मसिद्धान्तः. अतः अस्माकं संस्कृतमेव सर्वासां भाषाणामपि मूलम् इत्येव सम्प्रदायः इत्येव अङ्गीक्रियते. परन्तु आधुनिकभाषाविद्भिः नाम कुटुम्बत्वेन विभागः कृतः, अन्ततो गत्वा तत्र विशिष्य अस्माभिः अत्यन्तपरिशीलनं किमपि न कृतं, तैः कृतम् इति कृत्वा बहुभिः अनुसृतं, बहुभिः नानुसृतमपि. अनुसर्तव्यम् इति तु नास्ति, अस्माभिः किञ्चित् परिशोधनं कर्तव्यं. परिशोधनं नाम अस्माकं दृष्ट्या कर्तव्यम्. एतत् अहम् आन् रिकार्डिङ्ग् वदामि, तत् शोभते वा न वा इति न जानामि. बहुभिः परिशोधनं कृतं, परन्तु तत् परिशोधनं पाश्चात्यदृष्ट्या एव कृतम् इत्येव भाति. अस्माकं सिद्धान्तरीत्या परिशोधनं न कृतं. परिशोधनं तु कर्तुं शक्नुमः, धातुपाठाधारेण परिशोधनं कर्तुं शक्नुमः, गणपाठाधारेण परिशोधनं कर्तुं शक्नुमः, व्याकरणे विद्यमान मौलिकांशानाधार्य परिशोधनं कर्तुं शक्नुमः, पदानां सर्वासु भाषासु साम्यमाश्रित्यापि परिशोधनं कर्तुं शक्नुमः. परिशोधनाय श्रोतांसि बहूनि सन्ति, परन्तु परिशोधकाः तथा कार्यं न कुर्वन्ति यया रीत्या कार्यं कर्तव्यम् इति मम अभिप्रायः. अयं सिद्धान्तः इति न वदामि, अयं मम अभिप्रायः. मम अभिप्रायः शास्त्रसम्मतः एव भवति. शास्त्रदूरं चेत् अहमेव परिवर्तनं करोमि, शास्त्रदूरं नास्ति. महोदय, तृतीये श्लोके यत्र स्वयंभुवा इति अस्ति, तत्र बहुवचने तु स्वयंभुवाः इति भवति किल? विसर्गस्य तथा नास्ति. ब्रह्म स्वयंभू इति ब्रह्म इत्यर्थे तृतीय एकवचनार्थत्वेन प्रयुक्तं. स्वयंभुवा वर्णाः प्रोक्ताः इति अन्वयः. ओहो, अस्तु अस्तु, धन्यवादः. अस्तु, इदानीं कथं ते चतुष्षष्टिः वर्णाः सन्ति इति अत्र अनेन श्लोकेन उच्यते. स्वराः विंशतिः एकः, स्पर्शानां पञ्चविंशतिः, नाम एकविंशतिः स्वराः, पञ्चविंशतिः स्पर्शाः, यादयश्च यादयः अन्तस्थाः चत्वारः, ऊष्माणः चत्वारः, अष्टौ यादयः, एवं यमाः चत्वारः. एते सर्वे आहत्य एते चतुष्षष्टिः भवन्ति. चतुष्षष्टिः न गणनं कुर्मः. एकविंशतिः स्वराः, पञ्चविंशतिः स्पर्शाः इत्युक्ते षट्चत्वारिंशत् स्वराः स्पर्शाः, अष्टयादयः नाम ऊष्माणः चत्वारः, अन्तस्थाश्चत्वारः, एवञ्च षट्चत्वारिंशत् अष्टौ आहत्य चतुष्पञ्चाशद् अनन्तरं चत्वारः यमाः, एवञ्च अष्टपञ्चाशत्, एतावत् पर्यन्तम् अष्टपञ्चाशत् वर्णाः आगताः. अनन्तरम् इतोपि अनुस्वारः विसर्गः, अः कः पौ चापि पराश्रितौ नाम जिह्वामुलि उपत्मानियौ, एते चत्वारः नाम अष्टपञ्चाशत् चत्वारः द्विषष्टिः दुष्पृष्टः लकारः एकः चतुष्षष्टिः, एवं दीर्घ प्लुतलूकारः दुष्पृष्टः लकारः त्रिषष्टिः, दीर्घलूकारः चतुष्षष्टिः, आहत्य चतुष्षष्टिः वर्णाः सन्ति इति सामान्यार्थः. परन्तु अत्र महद्व्याख्यानं वर्तते. दुष्पृष्टः एव लुकारः नाम दुष्पृष्टतां प्राप्तः लुकारः अस्ति इति एकस्मिन् व्याख्याने अस्ति. दुष्पृष्टतां प्राप्तः प्लुतः लूकारः एकः अस्ति इति कृत्वा सः एकः वर्णः इति कुत्रचित् अस्ति. एवं रङ्गस्य अन्यद् वर्णत्वम् अस्ति अत्र, लकारस्य अन्यदपि वर्णत्वम् अस्ति अत्र. विचाराः सन्ति, व्याख्या सन्ति. सामान्यतया इमे चतुष्षष्टिः वर्णाः. अवगतं वा?
अत्र अन्यदपि वक्तव्यम् इदानीम् दुष्पृष्टश्चेति विज्ञेयो लुकारः कृते वच इत्यस्ति अत्र विज्ञेयो लुकारः इत्यत्र विज्ञेयो इति पाठः वर्तते इतः पूर्वमपि अस्मिन् विषये अस्माभिः चिन्तितं तत्र विज्ञेय लुकारः इत्यपि पाठः वर्तते विज्ञेयो लुकारः इत्यपि पाठः वर्तते बहुत्र विज्ञेयो लुकारः इति पाठः दृश्यते अतः अस्माभिः तदेव स्वीकृतं परन्तु क्वचित् पुस्तकेषु दुष्पृष्टश्चेति विज्ञेयो दधयो वध एव च इति अन्यः अपि पाठः अस्ति अयं पाठः मया द्वयोः पुस्तकयोरेव दृष्टः दुष्पृष्टश्चेति विज्ञेयः दधयोः दधयोः प्लुत एव दधयोः वध एव च इति दधयोः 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 वध एव च नाम इदानीम् इतः पूर्वं द्वयोः स्वरयोः मध्ये यः डकारस्य स्थाने आगच्छति सः एकः वर्णः ला इति भवति इति अस्माभिः इतः पूर्वम् उक्तं नाम तादृशवर्णः कोऽपि नास्ति इति प्रत्या नाम वक्तुं तेषां मते विज्ञेयो दधयो वध एव च इति पाठः अस्ति लुकारः इति स्थाने अवगतं वा इमे सर्वेपि व्याख्यासु उक्ताः विषयाः महोदय अत्र दुष्पृष्टः पदस्य अर्थः उच्चारणकाले अत्यन्तस्पर्शः भवति कुतः दुः अत्र एवं दुःस्पृष्टः एवं क्षणमेव अल्पस्पृष्टः एव अर्थमस्ति वा अल्पस्पृष्टः अल्पस्पृष्टः इति नास्ति क्षणमेव महोदय मम विचारे दुः इत्युक्ते केवलं बेड् नास्ति वा हार्ड आल्सो अपि दुर्गमः इत्युक्ते हार्ड दुर्गम गमन सो दैट्स व्हाट दुष्पृष्टः एवं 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 दुष्पृष्टः नाम अत्र ईषत् स्पृष्टः इति व्याख्यानेषु दीयते ईषत् स्पृष्टः नाम ईषत् स्पर्शेन अभिव्यञ्जतां गतः इत्यस्ति नाम ईषदेव स्पर्शः यस्य भवति सः दुष्पृष्टः इत्यस्ति अवगतं वा इदानीम् अतः एव अत्र महतः विचारस्य अपेक्षा अस्ति ओके ओके अस्तु अस्तु अनन्तरम् एतावत्पर्यन्तं चतुष्षष्टिः वा त्रिषष्टिः वा वर्णाः कथं भवन्ति इति विचारितं तदनन्तरम् अत्र वर्णोच्चारणरीतिः अस्मादारभ्यते आत्मा नाम प्रत्यगात्मा बुद्ध्या नाम बुद्ध्या स्वमत्या अर्थान् प्राप्य नाम वस्तुतः पदार्थाः लोके यथा भवन्ति तद्वत् अस्माकं बुद्धावपि भवन्ति तान् प्राप्य मनसा युज्यते किमपि कामेच्छया तदा मनः शरीरे उदरे विद्यमानं जठराग्निं प्रेरयति सः जठराग्निः उपरि गच्छति जठराग्निः वायुं जठराग्निः प्रेरयति जठराग्निः वायुं प्रेरयति वायुः उपरि गच्छति इति अत्र उच्यते आत्मा मनसा आत्मा बुद्ध्या अर्थान् समेत्य मनः युङ्क्ते विवक्षया किमपि वक्तु कामेच्छया मनः काया अग्निम् आहन्ति मनः जठराग्निं ताडयति सः मारुतं प्रेरयति जठराग्निः मारुतं प्रेरयति इदानीं मारुतगमनमाश्रित्य नाम सव नाम यज्ञे कथं तत्प्रयोगः कर्तव्यः इति अत्र उच्यते मारुतस्तु वर्षि चरन् मन्त्रं जनयति स्वरम् मारुतः वायुः उपरि चरन् मन्त्रं जनयति प्रातःकाले गायत्री छन्दसा युक्तः सन् मन्त्रध्वनिना प्रातःकाले सः जनयति वर्णं जनयति वायुः प्रातःकाले वस्तुतः अयं यज्ञाङ्गविषयः प्रातःकाले गायत्री छन्दसा युज्यते इत्युच्यते अनन्तरं मध्याह्नकाले त्रिष्टुप् छन्दसा युक्त्वा कण्ठे स्थित्वा मध्यमं स्वरं जनयति इत्युच्यते तृतीये अहनि
तृतीये अहनि तदा शिरोगस्सन् जगति छन्दसा युक्तः तृतीयं तारं स्वरं जनयति इत्यर्थः मा सोदीर्णः वर्णान् जनयति इत्युक्तं तत् जननं कथं भवति इत्युक्ते प्रातःकाले गायत्री छन्दसा योगो भवति मध्याह्नकाले त्रिष्टुप् छन्दसा योगो भवति तृतीये समये जगति छन्दसा योगो भवति जगति छन्दसा नाम एवं त्रिष्टुप् छन्दसा गायत्री छन्दसा एतत् सर्वं वस्तुतः यज्ञाङ्गे एव यज्ञकरणसा नाम सोमयागेषु तथा उच्चारणं मन्त्रस्वरेण मध्यमस्वरेण तारास्वरेण कर्तव्यमिति नाम अन्येषु अपि ग्रन्थेषु वर्तते अतः तदनुसारेण अत्रापि एतत् उक्तम् अनन्तरं सोदीर्णः मूर्ध्यभिहितः अभिहतः वक्त्रमापद्य मारुतः वर्णान् जनयते मारुतः नाम वर्णत्वेन रूपान्तरं प्राप्नोति इत्यर्थः वर्णान् जनयते नाम वायुरेव वर्णत्वेन रूपान्तरं प्राप्नोति तेषां विभागः पञ्चधा स्मृतः वर्णानां विभागः पञ्चधा भवति पञ्चप्रकारैः भवति कथम् इत्युक्ते एकः प्रश्नः उदीर्ण उदीर्ण पदस्य अर्थः कः अत्र सुदीर्णो मूर्ध्न्यभिगतो वक्त्रमापाद्य मारुतः वा मापद्य मारुतः आपद्य इत्येव अयं दोषः मया एकत्र परिहृतः अन्यत्र नाम पदविभागे परिहर्तव्यम् अस्ति वक्त्रमापद्य इत्येव वक्त्रम् आपाद्य इत्युक्ते निजन्ते भवति मास्तु वक्त्रम् आपद्य इत्येव पुस्तकेषु सर्वे प्रायः सर्वत्रापि आपद्य इत्येव अस्ति महोदय मम एकः प्रश्नः अस्ति कदाचित् तु शिक्षाशास्त्रस्य विषये अस्ति वा न वा इति अहं न जाने कदाचित् छन्दशास्त्रविषये यथा वर्णान् जनयते तेषाम् इति उक्त्वा तत्र छन्दरीत्या अवसानः अस्ति वा तर्हि तेषाम् इति मकारस्य मकारः इव उच्चारणीयः वा अनुस्वार इव उच्चारणम् अत्र छन्दसि किमुच्यते पादद्वयम् आहत्य सन्धिः भवेत् इति उच्यते नाम आद्यं पादद्वयम् एकम् अवशिष्टं पादद्वयम् अपरम् इति स्वीकृत्य भागद्वयत्वेन अस्माभिः विभागः कर्तव्यः इदानीं भवतां प्रश्नः अत्र सर्वत्रापि संहितायां सत्यम् वर्णान् जनयते तेषां विभागः इति सम्पूर्णतया एकया रीत्या एव वक्तव्यं तदा किं भवति अनुस्वारस्य स्थाने परसवर्णत्वेन वकार अनुनासिकवकारादेशेपि वक्तुं शक्यते विवक्षानुगुणेन तत्तु व्याकरणान् आश्रित्य तत्र तत्र यत् सूत्रं प्रवर्तते तत् प्रवर्तने अतः पादस्य द्वयोः पादयोः एकस्य पादस्य वयं द्रष्टुं न शक्नुमः द्वयोः पादयोः मिलित्वा एव द्रष्टुं अस्तु धन्यवादः अस्तु इदानीम् अपरान् श्लोकान् एकेपि पठन् दशश्लोकान् उदात्तः आम् एवम् एवम् उदात्तश्चानुदात्तश्च स्वरिदश्च स्वरास्त्रयः ह्रस्वो दीर्घः प्लुतो उप्लुत इति कालतो नियमा अचि उदात्ते निषादगान्धारौ अनुदात्त ऋषभस्धैवतौ स्वरितप्रभवाह्येते षड्ज मध्यम पञ्चमाः अष्टौ स्थानानि वर्णानाम् उरः कण्ठशिरस्तथा जिह्वामूलं च दन्ताश्च नासिकोष्ठौ च तालु च ओभावश्च विवृत्तिश्च शशसा रेफ एव च जिह्वामूलमुपमा च गतिरष्टविधोष्मणः विधोष्मणः यद्यो ओभावप्रसन्धानम् उकारादिपरं पदं स्वरान्तं तादृशं विधा विधाद्
विद्यात् यदन्यत् व्यक्तमूष्णम ऊष्मणः हकारं पञ्चमैरुक्तं अन्तस्ताभिश्च संयुतं उरस्यन्त तं विजानीयात् कण्ठ्यमाहुरसंयुतम् कंठ्यावहावीच्युयशाः तालव्याओष्ठजाबुपू स्यूर्मूर्धन्या ऋटुरषा दन्त्या लुतुलसाः स्मृताः जिह्वामूले तु कुः प्रोक्ता प्रोक्तो दन्त्योष्ठ्यो वः स्मृतो बुधैः ए ऐ तु कण्ठतालव्या ओ औ कण्ठोष्ठजौ स्मृतौ अर्धमात्रा तु कण्ठ्यस्य एकारैकारयोर्भवेत् ओकारौकारयोर्मात्रा तयोर्विवृतसंवृतम् संवृतं मात्रिकं ज्ञेयं विवृतं तु द्विमात्रिकं घोषा वा संवृताः सर्वे अघोषा विवृता स्मृताः अस्तु धन्यवादः इदानीं भवद्भिः तेषां श्लोकानाम् अध्ययनं आरम्भादेव पश्यामः नाम दशमात् एकादशादेव पश्यामः इदानीम् एकादशः श्लोकः एव उदात्त इदा इतः पूर्वं स्वरतः कालतस्थानात् प्रयत्नात् अनुप्रदानतः इति पञ्चधा वर्णानां विभागाः भवन्ति इत्युक्तं तत्र आदौ स्वरमाश्रित्य विभागाः कथं भवन्ति इत्युच्यते तत्र स्वरमाश्रित्य उदात्तः अनुदात्तः स्वरितः इति त्रयः भवन्ति अतः एतान् आश्रित्य वर्णेषु विभागः भवति इति अवगतम् अनन्तरं कालतः कथं विभागः भवति इत्युक्ते ह्रस्वः दीर्घः प्लुतः इति कालतः नियमाः भवन्ति नाम कालमाश्रित्य कालेन ह्रस्वः दीर्घः प्लुतः इति भेदाः वर्णेषु भवन्ति अवगतं वा वस्तुतः आ इति नाम त्रिषष्टिः चतुष्षष्टिः इत्यत्र अस्माभिः ह्रस्वानां गणना कृता उदात्तादीनां तत्र नाम जातिस्वीकारेण पृथक् तत्र निर्देशः नास्ति तानपि गणयामस्तर्हि वर्णानां सङ्ख्या इतोपि अधिका एव अत्र ह्रस्वत्वजातिः स्वीकृता ह्रस्वत्वजातौ उदात्ताः भवन्ति अनुनासिकाः भवन्ति तत्रापि निरनुनासिकाः भवन्ति एवं दीर्घेपि एवं कृतेपि एवं वयं गणयामस्तर्हि वर्णानां सङ्ख्या चतुष्षष्टिः इत्येव नास्ति इतोपि अधिकतमा भवति इदानीं उदा नाम का स्वरमाश्रित्य कालमाश्रित्य वर्णानां विभागः कथं भवति इत्युक्तं तदनन्तरम् इदानीम् उदात्तादीनां विषये उच्यते उदात्तः नाम कथं भवति इत्युक्ते उदात्ते निषादगान्धारौ नाम निषादगान्धारौ विमौ स्वरौ उदात्ते उदात्तजौ भवतः अनुदात्ते ऋषभधैवतौ ऋषभधैवतौ स्वरौ अनुदात्तजन्यौ भवतः स्वरितप्रभवाः एते षड्ज मध्यमपञ्चमाः षड्जस्वरः मध्यमस्वरः पञ्चमस्वरः एते त्रयः स्वरितप्रभवाः स्वरितात् जन्यन्ते नाम उदात्तानुदात्तस्वरिताः त्रयः एव स्वराः एतज्जन्याः इतरे निषादः गान्धारः ऋषभदैवतौ षड्जमधिपञ्चमाः एते सङ्गीतशास्त्रे प्रसिद्धाः एतेपि उदात्तानुदात्तस्वरितजन्याः भवन्ति अतः अत्र एतत् नाम एतमाश्रित्यापि अत्र भेदः न कृतः जातिमाश्रित्य अत्र विभागः कृतः अनन्तरम् इदानीं स्वरतः कालतः इत्युक्तं स्वरमाश्रित्य विभागः उक्तः कालमाश्रित्यापि विभागः उक्तः पुनः स्वरमाश्रित्य स्वरितजन्याः के भवन्ति इति तद्विषये उक्तम् अनन्तरं स्थानमाश्रित्य उच्यते अष्टौ स्थानानि वर्णानां उच्चारणस्थानानि अष्टौ भवन्ति
उरह कंठ शिरस्तथा उरह कंठः शिरः एवमेव जिह्वा मूलं दन्ताः नासिका ओष्ठौ तालु एते अष्ट वर्णानाम् उच्चारण स्थानानि एते अवयवाः वर्णानाम् उच्चारण स्थानानि इति स्वीकर्तुं शक्नुमः अनन्तरम् एक प्रश्न अत्र शिरः कुतः शिरः नाम मूर्ध एव शिरः नाम मूर्ध एवम् अनन्तरं प्रसङ्गवशात् प्रसङ्गवशात् अत्र नाम विसर्गस्य गतिः बहुधा भवति इति उच्यते वस्तुतः पुनः वदामि अत्र उक्ताः श्लोकाः बहुत्र शिक्षासु भवन्तः द्रष्टुं शक्नुवन्ति भवन्तः अन्यां यां काञ्चित् शिक्षां पठितुं स्वयं पठितुं प्रयत्नं कुर्वन्तु अत्र उक्ताः श्लोकाः बहवः तत्र भवन्ति सर्वासु शिक्षासु भवन्ति अयमपि श्लोकः तादृशेषु एकः सर्वासु वर्तते शिक्षासु इदानीं नाम विसर्गस्य गतिः अष्टप्रकारेण भवति Prasangavasat means environment. It indicates environment as according to the environment, how the visarga is produced by eight types. Is it? No, prasanga is according to the context. Prasanga is That's context. Right. Environment is not equal to context. I don't know exactly. But I do believe that environment is the word used in other senses. Yes. Ramah, okay. Sambuhu, Uhu. Yeah. That is other thing. Ramaha Shambhuhu, yeah, we have Visarga there. There we have Visarga, okay. But here in this sloka says that Visarga behaves in these eight ways. Probably application is also more appropriate than environment. Context or application, I think. Yes, context is more. Yeah. Okay. What is what lies before visarga and what lies after visarga? According to that, the visarga behaves. That is prasanga. Yeah, those rules cannot be explained here because that is not the part of Shiksha Shastra. Okay. In this Shiksha Shastra, only how the visarga behaves. This is what it's been explaining. Okay. Okay. But we need to depend on Vyakarana rules only. Where Visarga changes into Okara, where Visarga changes into Shakara or Shakara or Sakara. So we have the only source is Vyakarana. Okay. But here, phonologically, the observation is here. Okay. But when we go to Vyakarana, there is morphophonemics. You might have had morphophonemics word. Yeah, phonology is other thing. Morphophonemics is other thing. Morphophonetics where meaning and other environment is needed for morphology. Yeah, morphology is other thing. Morphophonemics is other thing. Okay. Morphophonemics is also one of the branches in modern phonology. So they do say morphonics is equal to sandhi. Up to some context, we can accept it. There is no problem. Okay. But in phonology, in general phonology, nobody observes meaning. Phonology means how do this sound behaves. That's it. Correct. Phonology and phonetics, these two treats in the same manner. But when you take morphophonology, situation and the meaning and everything involves there. So, our Vyakarana treats like morphophonetics, but this Shiksha Shastra only follows phonology. That's it. Not exactly phonology, phonetics. And there is a difference between phonology and phonetics. Nowadays, people do say phonetics is other thing and phonology is other thing. But strictly, we can bind that Shiksha is phonetics. Mahodaya, atra upatma, artha kaha? उपद्मा नाम उपद्मानीयः इत्येव अर्थः
नाम उप उप समीपे धमति इति उपद्मा समीपे धमति समीपे धमति इति उपद्मा इति वयम् डेरिवेशनली वक्तुं नाम व्युत्पत्त्या वक्तुं शक्नुमः परन्तु एतद् विषये मया सम्यक् उक्तं वा न वा पुनः विचारः कर्तव्यः कोशादिकं द्रष्टव्यं अहं यत्किञ्चित् उक्त्वा तदेव प्रामाणिकं वक्तुं शक्नोमि प्रामाण्यं किम् अस्ति इति द्रष्टव्यम् अस्तु अस्तु एवञ्च अत्र किमुच्यते इत्युक्ते विसर्गस्य प्रवर्तनं कथं भवति इत्युक्ते अष्टधा विसर्गः विपरिणामं प्राप्नोति इति अष्टप्रकाराः अत्र दीयन्ते तावदेव वो भावः ओकारत्वेन नाम वो भावं प्राप्नोति विवृत्तिं प्राप्नोति नाम सन्ध्यभावमेव प्राप्नोति रामः इह आगच्छ इत्युक्ते राम इह आगच्छ इति वदामः तत्र विसर्गस्य विवृत्तिः भवति विवृत्तिः नाम तस्य लोपो भवति परन्तु तत्र प्रकृतिभावः भवति सन्ध्यभावः विवृत्तिः नाम सन्ध्यभावः इत्यर्थः परन्तु व्याकरणे सन्ध्यभावः प्रकारान्तरेण उच्यते तत्र अन्या रीतिः अस्ति नाम पूर्वत्रासिद्धिम् इति मध्ये प्रेषति अत्र पूर्वत्रासिद्धिम् इति किमपि नास्ति विसर्गस्य विवृत्त्या विपरिणामः भवति इत्येव उच्यते नाम स्ट्रिक्ट्लि कथम् एतत् विवृत्तिः भवति इत्यादिकं तावत् व्याकरणेन ज्ञातव्यम् अथवा प्रातिशाख्येषु केचित् नियमाः उक्ताः कुत्र ओकारः भवति कुत्र विवृत्तिः भवति कुत्र शेषशाः भवन्ति इत्यादिकं परन्तु तत्रापि पाणिनीयव्याकरणनियमसमनियमाः एव भवन्ति विशिष्टाः नियमाः न सन्ति नामानि कदाचित् भिन्नानि भवन्ति पाणिनीयव्याकरणे यानि नामानि तान्येव न स्वीकृतानि भिन्नानि भिन्नानि अपि नामानि भवन्ति अस्तु एवञ्च अष्टौ प्रकाराणि विसर्गस्य गतिः भवति इति अत्र उच्यते अत्र प्रत्येकम् उदाहरणं प्रायः पूर्वं मया उक्तं तत् स्मरन्तु ओभावः विसर्गस्य कथं भवति विवृत्तिः कथं भवति शशस वर्णत्वेन कथं भवति जिह्वामूल्यत्वेन कथं भवति उपध्मानीयत्वेन कथं भवति इत्यादिकं सर्वम् इतः पूर्वम् उक्तम् इदानीं समयः नास्ति इति कृत्वा तन्न उच्यते अनन्तरम् इदानीम् ओभावः इत्युक्तं ओभावः यत्र यत्र ओकारः अस्ति तत्र सर्वत्रापि विसर्गः एव ओकारत्वेन रूपान्तरं प्राप्नोति वा इति शङ्का तस्याः शङ्कायाः समाधानत्वेन अयं श्लोकः उच्यते नाम यत्र ओकारः अस्ति सर्वत्रापि विसर्गस्य स्थाने ओकारः आगतः इति नास्ति परन्तु यदा वयं पदविभागं कुर्मः तदा उकारादिपरं किमपि भवति तर्हि सः विसर्गः स्वरस्थाने एवम् उकारस्य स्थाने च आगतः इति ज्ञातव्यम् अन्यथा ऊष्मणः स्थाने नाम विसर्गस्य स्थाने आगतः विसर्गः इति ज्ञातव्यम् अवगतं वा पदविभागः कथं कर्तव्यः इति शङ्का पदविभागः कथं कर्तव्यः इत्यत्र तु पुनः व्याकरणमेव शरणम् अत्र पदविभागः कथं कर्तव्यमिति किमपि न उच्यते स्ट्रिक् नाम एतदेव उच्यते विसर्गस्य एवं विपरिणामः भवति तावदेव नाम टिपिकल् फोनेटिक्स् दट्स् इट् तत्र अर्थः निमित्तं इत्यादिकम् अत्र शिक्षायां नास्ति अन्यत्र नियमादिकम् उच्यते यदि ओभावप्रसन्धानम् उकारादिपदं नाम उकारादिपदं यदा परं भवति तदा स्वरान्तम् ओकारं स्वरान्तं नाम स्वरस्य नाम अकारस्य उकारस्य च स्थाने आगतम् ओकारं विद्यात् यदन्यत् नाम उकारादिपदं यदा नास्ति तदा ऊष्मणः एव विसर्ग ओकारः इति विद्यात् ऊष्मणः व्यक्तं ओभावं विद्यात् नाम ऊष्मणः स्थाने एव स्थाने एव आगतः ओकारः इति विद्यात् जानीयात् अवगतं वा इतः परं प्रसन्दानं पदस्य अर्थं किं महोदय किमिति प्रसन्दानं ओभावप्रसन्धानं ओभावप्रसन्धानं नाम ओभाव मेलनम् उच्चारणम् इत्यर्थः प्रसन्धानं नाम सन्धानं नाम मेलनम् ओकारप्रसन्धानं नाम ओकारत्वेन उच्चारणम् क्षणमेकम् अहं किञ्चित् अत्र व्याख्यायां किं सम्यक् उक्तमिति दृष्ट्वा पुनः वदामि इदानीम् उदाहरणं द्रष्टुं तु शक्नुमः उदाहरणं गङ्गोदकम् इत्यस्ति गङ्गोदकं नाम गङ्गा उदकम् इति वयं पदविभागं कुर्मः तदा उदकम् इति पदम् उकारादिपदमस्ति अतः गङ्गोदकम् इत्यत्र ओकारः स्वर नाम अकारस्य एवम् उकारस्य च स्थाने आगतः इति ज्ञायते अवगतं वा
इदानीं रामो गच्छति इत्यस्ति रामो गच्छति इत्यत्र पदविभागः क्रियते चेत् रामः गच्छति इत्यस्ति नाम परपदं तावत् उकारादि नास्ति गकारादि अस्ति अतः उकारादि नास्ति इति कृत्वा रामो गच्छति इत्यत्र ओकारः विसर्गस्य स्थाने आगतः इति ज्ञातव्यम् अवगतं वा कस्यापि पदस्य ओकारः स्वभावेन अन्ते न आगच्छति कस्यापि स्वभावते ओकारादि पदं नास्ति इत्युक्ते हे हे विष्णो इत्यस्ति हे हे विष्णो इत्यत्र सम्बोधनप्रदम एवम् एवं हे विष्णु इत्यादिषु उकारस्य स्थाने आगतः अयम् ओकारः एवं खलु व्याकरणप्रक्रिया तथा एव उच्यते इदानीं केवलम् ओकारान्तमपि इदानीं गौ नाम गौः इत्यत्र औकारः अस्ति एगौः गो इति प्रातिपदिकम् ओकारान्तप्रातिपदिकमस्ति तत्रापि डोस् इति प्रत्ययः उच्यते डोस् प्रत्यये डोस् प्रत्यये ओकारः सः सः स्वतः विद्यमानः एव ओकारः इति स्वीक्रियते परन्तु इदानीं तत्र पदविभागं तत्र क इति एकं पदम् उ इति अपरं पदं वयं पदविभागं कर्तुं न शक्नुमः यत्र सहजतया ओकारः अस्ति अतः उकारादिपदं यदा भवति तदा ओकारः ऊष्मणः स्थाने न आगतः स्वरस्य एवम् उकारस्य च स्थाने आगतः इति ज्ञातव्यम् अवगतम् इदानीम् ओकारः यत्र सहजतया वर्तते तत्र पदविभागेन वयम् उकारं वा अथवा अन्यं वर्णं वा प्राप्तुं न शक्नुमः महोदय यदि ओकारः अस्ति उदाहरणं हे गुरो हे गुरो अद्य तत्र सन्धि अस्ति वा सन्धि कर्तुं शक्यते सन्धिं कर्तुं शक्नुमः हे गुरो सन्धिं कर्तुं किन्तु सम्बोधनप्रथम सन्धिं कर्तुं तथा न शक्नुमः अतः कृतप्रकृत्य आचिनित्यमिति प्रकृतिभावादिकं प्रवर्तते हे गुरो अद्य इत्येव वक्तव्यं पुनः व्याकरणमेव शरणम् अन्ततो गत्वा कुत्र किं भवति इति निर्णायकं तावत् अत्र वयं केवलं एतद् अस्ति इति आपाततः ज्ञातुं शक्नुमः अथवा प्रातिशाख्यं प्रति गन्तव्यं प्रातिशाक्ष्येषु पुनः इमे नियमाः अस्तु अत्र ऊष्मणः इति शब्दः विसर्गं सूचयति वा एवं यतः अन्येषां शेषस वर्णानां शेषसः इति सर्वेषां नाम ओकार विवृत्ति शेषस वर्ण इत्यादि अष्टप्रकारैः दर्शनं नास्ति लोके अतः व्याख्यानेषु सर्वत्रापि ऊष्मपदस्य विसर्गस्यैव ग्रहणम् इत्येव उच्यते यथा एतत् सर्वं प्रयोगमाश्रित्येव उच्यते शिक्षाशास्त्रं वा अथवा व्याकरणशास्त्रं वा सर्वमपि शास्त्रं प्रयोगाधीनं प्रयोगाधीनमिति कृत्वा मया यथा प्रयुज्यते तदेव शरणमिति न वक्तव्यं शिष्टानां प्रयोगः एव अस्माकं प्रमाणम् शिष्टाः नाम के इति पुनः शिष्टानां लक्षणम् उच्यते धर्मशास्त्रे उच्यते व्याकरणेपि उच्यते सर्वत्रापि उच्यते ये शिष्टाः सन्ति तेषाम् उच्चारणं तेषां प्रयोगादिकम् आधारीकृत्य शास्त्राणि प्रयुक्तानि अत्र ऊष्मणः वदतु वदतु अतः शशसवर्णानां गोकार विवृत्ति शशसवर्णत्वेन एवं जिह्वामुपध्मानीयत्वेन च शिष्टलोकप्रयोगेषु कुत्रापि न सन्ति इति कृत्वा ऊष्मपदस्य केवलं विसर्गः एव गृह्यते ऊष्मपदस्य विसर्गस्यैव ग्रहणं भवति प्रातिपदिकं किम् अथवा नो चेत् प्रथमैकवचनरूपं किं तदा भवति तदा नाम कस्य ऊष्मन् इति प्राप्यते ऊष्मन् विषये भवति पृच्छतु हा ऊष्मन् तत्र ऊष्म शशसः ऊष्माणः इति वदामः तत्र तत्र ऊष्मा ऊष्माण ऊष्माणः इति शब्दः ऊष्मा इति स्त्रीलिङ्ग ऊष्मा इति स्त्रीलिङ्गपदं वा तत्र भवति वा स्त्रीलिङ्गे नास्ति स्त्रीलिङ्गे नास्ति नकारान्त नकारान्त पुंलिङ्गे एव इदानीं भवती एवं प्रसङ्गवशात् किमपि उक्तवती मया अन्यत् स्मृतम्
इदानीं सकारान्तं पदं किमपि अस्ति मनस् इत्यादिकं तत्र सकारः विसर्गत्वेन रूपान्तरं प्राप्नोति विसर्गः पुनः परम्परया वो भाव विवृत्त्यादिभेदेन पुनः रूप प्रभेदं प्राप्नोति अवगतं वा सकारस्य विषये एतद् उच्यते तालव्यसकारान्तं पदं किमपि अस्ति तर्हि पुनः तत्र जस्त्वादिकं प्रवर्तते तत्र एवं भवितुं नार्हति हकारः हकारः पुनः जस्त्वादिकं नाम धत्वादिकं प्राप्य पुनः नाम डकारादिपदत्वेन तकारादिपदत्वेन वा रूपान्तरं प्राप्नोति अन्ततो गत्वा विसर्गस्यैव अथवा सकारस्य वा एवं विध प्रयोगः दृश्यते अत्र तु ऊष्मन् इति प्रातिपदिकम् ऊष्माणः शशसः तत्र ऊष्मा इति प्रातिपदिकम् तथा न सर्वत्रापि ऊष्मन् इत्येव प्रातिपदिकशेषसः इति प्रथम बहुवचने इति अस्ति इति कृत्वा शेषसः ऊष्मानः इति बहुवचने तत्र प्रयुज्यते इदानीम् अत्र ऊष्मणः इति षष्ठ्येकवचने वर्तते ऊष्मणः व्यक्तम् विद्यात् नाम ऊष्मणः स्थाने आगतम् इति जानीय इत्यर्थे अत्र ऊष्मणः इति षष्ठ्यन्तत्वेन प्रयुक्तम् अत्रापि ऊष्मा ऊष्मण ऊष्मा ऊष्माणः एवमेव भवति पञ्चमी पञ्चमी च षष्ठी च ऊष्मणः धन्यवादः द्वितीय बहुवचन द्वितीय बहुवचन सर्वात्मना राजन् शब्दस्य राजन् शब्दैव नास्ति नाम नकारान्त शब्दैव नकारान्तशब्दः अयं सामान्य भवन्तः कुत्रापि ब्रह्मा ब्रह्मानौ ब्रह्माणः एवं ब्रह्मन् शब्दैव एवं सम्यक् सम्यक् अस्तु भवताम् एतावन्तः सन्देहाः भवन्ति तर्हि पुनः वयम् इतोपि कक्षाद्वयं स्वीकुर्मः इत्येव चिन्तयामि तत् श्वः किं भवति इति न ज्ञायते इदानीं भवतां सन्देहाः इतोपि सन्ति वा इतोपि सन्ति तर्हि पुनः तिस्रः वा चतस्रः वा कक्षाः अपेक्षिताः भवन्ति आम् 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 महोदय सर्वेषां किञ्चित् कष्टमस्ति एतत् रिविजन् अस्ति न रिविजन् एव अतः रिविजन् एव कुर्मः मया श्वः अन्तिमकक्षा इति चिन्तितं परन्तु इदानीं श्वः अन्तिमकक्षा नास्ति पुनः अग्रिमसप्ताहः स्वीकर्तव्यः इत्येव पुनः स्वीकुर्मः इदानीं तावता नाम उत्पातः किमपि न भवति स्वीकर्तुं स्पष्टं करणीयम् महोदय परीक्षाविषये एकः प्रश्नः परीक्षायां श्वः परीक्षाविषये सम्पूर्ण विषयाः उच्यन्ते श्वः उच्यन्ते परीक्षाविषयाः सर्वेपि उच्यन्ते इदानीम् अहं यत्किञ्चित् वदामि पुनः तस्यापि परिवर्तनं भवितुम् अर्हति अतः यतः अहं न जानामि तद्विषये मया यच्चिन्तितं तैः यच्चिन्तितम् उभयोः मेलनं कृत्वा कश्चन निर्णयः स्वीकरिष्यते प्रायः तत् तस्य उद्घोषः भविष्यति श्वः इति अहं चिन्तयामि तदनन्तरं भवतां प्रश्नस्य तत्रैव समाधानं लभ्येत यदि न लभ्येत भवन्तः प्रष्टुं शक्नुवन्ति धन्यवादः अस्तु श्वः मिलामः पुनः भवन्तः चिन्तयन्तु यदि सन्देहादिकं भवति तर्हि वयम् इतोपि कक्षाः स्वीकर्तुं शक्नुमः राधिका महोदय भवत्याः हस्तः उत्थापितः अस्ति किमर्थम् अद्य यथा कृतं तथैव प्रति श्लोकार्थं भवान् विवृणोति चेत् सम्यक् रिविजन् भवति इति अहं चिन्तयामि तथैव तर्हि अग्रिमसप्ताहे अपि अहं स्वीकुर्मः अग्रिमसप्ताहः अपि स्वीक्रियते चेत् पर्याप्तं श्वः किञ्चित् भवितुं नाम भवेत् तद् भविष्यति ततः परमपि वयं स्वीकर्तुं शक्नुमः चिन्ता कर्तुमस्ति